श्रीमद् वाल्मीकिरामायणं बालकाण्डम् एकोनचत्वारिंशः सर्गः। सगरयज्ञवर्णनम्। इन्द्रेण मायया अश्वापहरणं सगराज्ञया तत्पुत्रैः षष्टिसहस्रैर्धरणीविभेदनं ततो देवानां प्रजाक्षोभसम्भ्रान्तमनसां ब्रह्मणे तन्निवेदनम्। विश्वामित्रवच श्रुत्वा कथान्ते रघुनन्दनः उवाच परमप्रीतो मुनिं दीप्तमिवानलम्। श्रोतुमिच्छामि भद्रन्ते विस्तरेण कथामि माम्। पूर्वजो मे कथं ब्रह्मन् यज्ञं वै समुपाहरत्। तस्य तद्वचनं श्रुत्वा कौतूहलसमन्वितः विश्वामित्रस्तु काकुत्स्थम् उवाच प्रहसन्निव। श्रूयतां विस्तरो राम सगरस्य महात्मनः शङ्करवशुरो नाम्नो हिमवानिति विश्रुतः। विन्ध्यपर्वतमासाद्य निरीक्षेत परस्परं तयोर्मध्ये समभवद्यज्ञः सपुरुषोत्तम तयोर्मध्ये समभवत् अयज्ञः सपुरुषोत्तम स हि देशो नरव्याघ्र प्रशस्तो यज्ञकर्मणि। तस्याश्वचर्यां काकुत्स्थ दृढधन्वा महारथः। अंशुमानकरोत्तात सगरस्य मते स्थितः तस्य पर्वणि तं यज्ञं यजमानस्य वासवः। राक्षसीं तनुमास्थाय यज्ञियाश्वमपाहरत्। क्रियमाणे तु काकुत्स्थ तस्मिन्नश्वे महात्मनः। उपाध्यायगणाः सर्वे यजमानमथाभ्रुवन् अयं पर्वणि वेगेन यज्ञियाश्वे पनीयते। हर्तारं जहि काकुत्स्थ हयश्चैवोपनीयताम्। यज्ञच्छिदं भवत्येतत् सर्वेषामविश अशिवायनः। तत्तता क्रियतां राजन् यज्ञोच्छिद्रकृतो भवेत्। सोपाध्यायवच श्रुत्वा तस्मिन् सदसि पार्थिवः षष्टिं पुत्रसहस्राणि वाक्यमेतत् उवाचः। गतिं पुत्रा न पश्यामि रक्षसां पुरुषशभाः। मन्त्रपूतैर्महाभागैरास्तितोऽपि महाक्रतुः तद्गच्छत विचिन्वध्वं पुत्रका भद्रमस्तु वः। समुद्रमालिनीं सर्वां पृथिवीमनुगच्छत। एकैकं योजनं पुत्रा विस्तारमभिगच्छत। यावद् उत्तरगसं दर्शस्तावत् स्वनत मदिनीं तमेव हयहर्तारं मार्गमानाममाज्ञया। दीक्षितः पौत्रसहितः सोपाध्यायम गणस्त्वहम्। इह स्थास्यामि भद्रं वो यावत्तुत्तरगदर्शनं। ते सर्वे हृष्टमनसो राजपुत्रा महाबलाः। जग्मुर्महीतलम् राम पितुर्वचनयन्त्रिताः। गत्वा तु पृथिवीं सर्वाम् अदृष्ट्वा तं महाबलाः। योजनायाम् अविस्तारम् एकैको धरणीतलं विबुधुः पुरुषव्याघ्रा वज्रस्पर्शसमैर्भुजैः शूलैरशनिकल्पैश्च हलैश्चापि सुदारुणैः।
विद्यमाना वसुमती ननादरघुनन्दन नागानां वद्यमानानां असुराणां च राघव राक्षसानां दुराधर्षं सत्त्वानां निनदो भवन् योजनानां सहस्राणि षष्ठीं तु रघुनन्दन भिपिदुर्धरणीं राम रसातलमनुत्तमम् एवं पर्वतसंबाधं जम्बूद्वीपं नृपात्मजाः स्वनन्तो नृपशार्दूल सर्वतः परिचक्रमुः ततो देवा सगन्धर्वा सासुरा सह पन्नगाः सम्भ्रान्तमनसः सर्वे पितामहमुपागमन् ते प्रसाद्य महात्मानं विषण्णवदनास्तदा ऊचुः परमसन्त्रस्ता पितामहमिदं वचः भगवन् पृथिवी सर्वा खन्यते सगरात्मजैः भवश्च महात्मानो वध्यन्ते जलचारिणः अयं यज्ञहरोऽस्माकं येनाश् ोपनीयते इति ते सर्वभूतानि हिंसन्ति सगरात्मजाः इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे एकोनचत्वारिंशः सर्गः।